अथ नवमोऽध्यायः श्रीसद्गुरुरुवाच यत्र गंगा च यमुना यत्र चैव सरस्वती तदेव तीर्थप्रवरं देवानामपि दुर्लभं ग्रहाणां च यथा सूर्यो नक्षत्राणां यथा शशि तीर्थानाम् उत्तमं तीर्थं प्रयागाख्यम् इदं स्मृतं चराचराश्च ये जीवाः तथैव मनुजादयः प्रयागं तीर्थमाश्रित्य वैकुण्ठं यान्ति ते अचिरात् ये वसिष्ठादयस्तत्र ऋषयः सनकादयः तेऽपि प्रयागजं तीर्थं सेवन्ते च पुनः पुनः प्रयागे तु नरो यस्तु माघस्नानं करोति च स वै चतुर्भुजो भूत्वा वैकुण्ठे रमते चिरम् भरद्वाजः कुलपतिः प्रयागे निवसन् मुनिः सार्धं शिष्यसहस्रेण तपश्चक्रे दृढौ रतः केचित् स्वाध्यायनिरता केचित् जपपरायणाः केचित् यज्ञकरा केचित् योगाभ्यासपरास्तथा उपवासपरा केचित् केचित् पञ्चाग्निमध्यगाः फलाहारपरा केचित् शीर्णपर्णाशनास्तथा केचित् सलिलमग्नाश्च केचित् वृक्षनिवासिनः निराहारास्तथा केचित् मुनयो वायुभोजनाः एकपादेन तिष्ठन्तः कुर्वन्तः शिरसासनं नानाविधां तपश्चर्यां कुर्वन्ति मुनयः सदा साक्षात्कर्तुं जगन्नाथं माधवं मधुसूदनम् अष्टाक्षरपराः केचित् द्वादशाक्षरतत्पराः षडक्षरपराः केचित् एकाक्षरपरायणाः गायत्री जपनिष्ठाश्च पुरश्चरणतत्पराः जितेन्द्रियाजितक्रोधा प्रशान्तहृदयाश्च ते क्वचित् ब्रह्मविचारं ते कुर्वन्ति च परस्परम् क्वचिन्मौनेन तिष्ठन्ति ध्यायन्तो ब्रह्मनिष्कलम् वानप्रस्था महात्मानो गृहस्थाश्च क्वचित् क्वचित् सन्यासिनो महाशान्ता नैष्ठिका ब्रह्मचारिणः सर्वेऽपि सन्ततं तत्र तीव्रं कुर्वन्ति साधनम् साक्षात्कर्तुं श्रीनिवासं शमादिगुणसंयुताः ऊर्ध्वपुण्ड्रधराः सर्वे जटावल्कलधारिणः पद्माक्षतुलसीमाला धारिणश्चोपवीतिनः वर्णाश्रमकुलाचार निरता वैदिकास्तथा पाषण्डदोषरहिता भगवद्ध्यानतत्पराः अन्योन्यप्रेमसंयुक्ता जगत्कल्याणकारकाः विमुखा लोकधर्मेषु सन्ततं परमार्थिनः यदृच्छा लाभसन्तुष्टाः परिग्रहविवर्जिताः आर्जवेनैव संयुक्ता सत्यधर्मपरायणाः एवं भूता महात्मानो मुनयस्तु सहस्रशः प्रयागे निवसन्तस्ते तपश्चक्रुः सुमङ्गलं तेषां पादाब्जरजसा पवित्रं धरणीतलम् तेषां च ब्रह्मघोषेण पवित्रं गगनं तथा अष्टाक्षरजपं चक्रे भरद्वाजस्तु कोटिशः पुरश्चर्यां तथा चक्रे शिष्यैः साकं महामुनिः अग्निकुण्डे हरिं साक्षात् भावयन् मुनिपुङ्गवः पूर्णाहूतिं ददौ भक्त्या विष्णवे परमात्मने तदा नारायण श्रीमान् शङ्खचक्रगदाधरः आविर्भूतप्रसन्नात्मा मुनीनां दर्शनं ददौ
देवदेवं वासुदेवं सर्वदेव नमस्कृतं दृष्ट्वा चक्रे स्तुतिं पुण्यां भरद्वाजो महामुनिः। भरद्वाज उवाच अद्य मे सफलं जन्म चाद्य मे सफलं तपः नयनानन्दमूर्तेस्ते दर्शनं प्राप्तमीदृशं देवदानवसिद्धानां किन्नराणां तथा नृणां रक्षसामपि यक्षाणां दुर्लभं तव दर्शनं प्राप्तुमर्हति को लोके भक्तिसाधनवर्जितः दर्शनं तव गोविन्द सुराणामपि दुर्लभम् पाषण्डिनां नास्तिकानां लौकिकानां जगत्पते अदृश्योऽसि सदैव त्वं विमुखानां त्वयि प्रभो ये तु त्वां द्रष्टुमिच्छन्ति भक्तिसाधनतत्पराः तेषां दृष्टिपथं गत्वा ददासि आनन्दमीदृशम् आश्चर्याणां महाश्चर्यं सुखानां परमं सुखं साध्यानां परमं साध्यं भगवं स्तव दर्शनं फलं हि परमं साध्यं इदं सर्वोत्तमोत्तमं परमानन्दमूर्तेस्ते दर्शनं खलु माधव तथापि मायया मुग्धा स्वल्पसौख्यपरायणाः जीवन्ति लोकायतिनः त्वयि नित्यं पराङ्मुखाः दिक्तेषां जीवनं लोके विमुखानां नृणां त्वयि विवेकवर्जितानाञ्च पशुवत् जीवतामिह घोरं तपः कुर्वताञ्च नराणां हठयोगिनाम् अष्टैश्वर्यविमुग्धानां दुर्लभं तव दर्शनं कर्मठानां वैदिकानां काममोहितचेतसां फलार्थिनां विमूढानां दुर्लभं तव दर्शनं दृढवैराग्ययुक्तानां यतीनां च महात्मनां तथा कैवल्यकामानां दुर्लभं तव दर्शनं कुर्वतां च तपोघोरं वसतां च वनान्तरे शापानुग्रहसिद्धानां दुर्लभं तव दर्शनं वर्णाश्रमविहीनानां वृथा काषायधारिणां पाषण्डिनां नास्तिकानां दुर्लभं तव दर्शनं लोकधर्मपराणां च काञ्चनासक्तचेतसां कुटुम्बाक्रान्तचित्तानां दुर्लभं तव दर्शनं देवानामपि दैत्यानां मुनीनां यक्षरक्षसां सिद्धानां योगिनां चैवं दुर्लभं तव दर्शनं साक्षात्कर्तुं जगन्नाथं स्वच्छन्दगतिमीश्वरं स्वानन्दरससम्पूर्णं त्रिलोक्यामपि कोऽर्हति सत्सङ्गलाभनिरताः कथाश्रवणतत्पराः नामसङ्कीर्तनानन्दनिमग्नाः पुलकञ्चिताः आनन्द बाष्पसुस्निग्ध नयनाः प्रेमपूरिताः गद्गदस्वरसम्पन्नाः दृढविश्वाससंयुताः वैदिका धार्मिकाश्चैवं जितक्रोधा जितेन्द्रियाः अष्टाक्षरजपप्रीता ध्यानसंलग्नचेतसः युक्ता विरहतापेन निद्राहारविवर्जिताः कृशाः प्रलापसंयुक्ता नित्यं दर्शनकाङ्क्षया पुण्यतीर्थनिवासाश्च लोकसङ्गविवर्जिताः सदाचारेण संयुक्ताः शास्त्रमार्गानुसारिणः द्वादशाक्षरविद्याया निरता निर्मलाशयाः दर्शनं कर्तुमर्हन्ति त्वदीयाः तव माधव अन्यसाधनदूरस्थो दुराराध्यसुरैरपि भक्तिमात्र प्रसन्नोऽसि भक्तवत्सला माधव।
काम्यार्थ भक्तियुक्तानां ददासि त्वं तु कामितं तथा निर्व्याज भक्तानां ददासि तव दर्शनं अत्रैव तद सानिध्यं लोकानुग्रह काम्यया गुरुत्वं नित्यकल्याण निर्मलानंद विग्रह। श्री सद्गुरुर्वाच एवं स्तुतो जगन्नाथः देवदेव श्रियःपतिः उवाच मधुरं वाक्यं भरद्वाजं महामुनिं। श्री भगवानुवाच युष्माकं साधनैः प्रीतो भूतोऽहं दृष्टिगोचरः दुर्दर्शोऽहं अभक्तानाम् अलसानां कुयोगिनाम् अहम् अर्चावतारेण कुर्वन् सान्निध्यमात्रगी ददामि कामितं सर्वं नृणाम् अज्ञानिनामपि। श्री सद्गुरुर्वाच इत्युक्तो विष्णुना तत्र भरद्वाजो महामुनिः माधवाख्यां प्रतिष्ठाप्य मूर्तिम् आनर्च सादरम् त्रिवेणी संगमे पुण्ये वेणी माधवमच्युतं पश्येद् भाग्यवतां श्रेष्ठो मंगलावसरे नरः। सीता सीते यत्र तरंगचामरे नद्यो विभाते मुनि भानु कन्यके लीलातपत्रं वटये वसाक्षात् सतीर्थराजो जयति प्रयागः। श्री हरे नमः श्री हरये नमः श्री हरये नमः। गोपिका जीवनस्मरणं गोविंदा गोविंदा। इति श्री श्री कृष्ण प्रेम महाप्रभु विरचिते दिव्यदेश वैभवे प्रथम भागे प्रयाग महात्म्यं नाम नवमोऽध्यायः। जय बोलो प्रेमिकेन्द्र सद्गुरु महाराज की जय।